योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य एतस्य श्रावणमासस्य च अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः भगवन्तः रसराजप्रभवः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थसमुपासकाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन अद्य पुनरेकवारम् अस्माभिः श्रावणमासे कृष्णपक्षे षष्ठ्यां गुरुवासरे एतदनुसारम् ऑगस्ट मासस्य 14 दिनाङ्के 25-उत्तर-2000तमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां समेषां स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणपूर्वकं मङ्गलमयीं यात्रां कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः अहं पदार्थस्य निरूपणं कुर्वन्ति। भगवत्पादैः अहं पदार्थः निरूप्यते। अत्र अहं पदार्थस्य परिचयोऽपि प्रदत्तः। अहं पदार्थस्य नाम कस्य पदार्थस्य एवं च परमं चरमं लक्ष्यं जीवात्मना कः अस्ति, किं तत्त्वं ज्ञेयमस्ति, एवं च तत्तत्त्वं कुत्र विराजते। अस्मासु एव सर्वं वर्तते, किन्तु तद्द्रष्टुम् अस्मासु यदस्ति तद्द्रष्टुं दृष्टिकोणः नास्ति। दृष्टिकोणप्रदानात्मकं कर्म सद्ग्रन्थः करोति, सद्गुरुः करोति। तर्हि अनेन सद्ग्रन्थेन भगवत्पादानां प्रेरणया कृपाप्रसादेन च तादृशः एकः दृष्टिकोणः यदि अस्माभिः प्राप्यते चेदस्माकं समेषामपि जीवनं मङ्गलं भविष्यति। केवलं न श्रुत्वा अपि तु श्रवणानन्तरं मननं मननानन्तरं चिन्तनं चिन्तनानन्तरं निदिध्यासनम् इयमपि यात्रा यदि भवति। कारणं शुकरहस्योपनिषत् कथयति श्रवणं तु गुरोः पूर्वं मननं तदनन्तरं निदिध्यासनमित्येतत् पूर्णबोधस्य कारणम्। बोधः अर्थात् ज्ञानं, तद्ज्ञानं तदानीं पूर्णं भवति यदा एतस्मिन् श्लोके या प्रक्रिया प्रदत्ता वर्तते, यानि सोपानानि दर्शितानि सन्ति, तेषां सोपानानाम् अस्माभिः आश्रयः क्रियते, पालनं क्रियते चेत् तर्हि आदौ तु श्रद्धया श्रवणं कर्तव्यं भवति।
शुश्रूषा श्रवणं चैव ग्रहणं धारणं तथा ऊहापोहार्थविज्ञानं तत्त्वज्ञानं च धीगुणाः। तर्हि एवं प्रकारेण एकवारं तु श्रद्धया श्रोतव्यं भवति। श्रवणं तु गुरोः पूर्वं, मननं तदनन्तरं चिन्तनं मननं च कर्तव्यं भवति। निदिध्यासनम् इत्येतत् यत् ज्ञानं श्रुतमस्ति, यः बोधः श्रुतः अस्ति, तस्य अनुभूतिः अपि कर्तव्या। तदर्थं निदिध्यासनशब्दः बहु विलक्षणशब्दः शास्त्रेषु निरूपितः प्रतिपादितश्च वर्तते। तदानीं बोधः पूर्णबोधः भवति। अस्माभिः श्रवणं कृतं तर्हि श्रवणमेव परमं चरमं सोपानं नास्ति, तत्तु प्रथमं सोपानम् अस्ति, तत्तु अस्माभिः श्रद्धया श्रूयते। किन्तु श्रवणात्मकं कर्म यदा पूर्णं भवति तदनन्तरं सोपानद्वयं ततोप्यवशिष्टं वर्तते। तयोः सोपानयोः परिपालनम् अस्माभिः श्रद्धया क्रियते चेत् इयं यात्रा भवति पूर्णा। तर्हि अस्यां यात्रायाम् अहं पदार्थनिरूपणे पुनरेकवारं भगवत्पादाः अग्रे कथयन्ति। त्यजाभिमानं कुलगोत्रनाम रूपाश्रमेष्वार्द्रशवाश्रितेषु लिङ्गस्य धर्मानपि कर्तृतादीन् त्यक्त्वा भवाखण्डसुखस्वरूपः। तदेव छन्दः, आदौ पदच्छेदः, प्रप्रथममेव क्रियापदं स्थापितमस्ति, किन्तु पदच्छेदपूर्वकम् अस्माभिः अर्थग्रहणं कर्तव्यमस्ति। त्यज अभिमानं, कुल गोत्र नाम रूप आश्रमेषु आर्द्रशव आश्रितेषु लिंगस्य धर्मान् अपि कर्तृतादीन् त्यक्त्वा भव अखंड सुखस्वरूपः इति पदच्छेदः। पदच्छेदः पदार्थोक्तिः विग्रहो वाक्ययोजना आक्षेपश्च समाधानं व्याख्यानं षड्विधं स्मृतम्। तर्हि पद्येऽस्मिन् श्लोकेऽस्मिन् भगवत्पादाः कथयन्ति यत् अभिमानं त्यज। मनुष्यस्य अयमेव परमः शत्रुः वर्तते, अभिमानः। तम् अभिमानं त्यज। अहंकारः, अभिमानः अध्यात्म मार्गे अयं शत्रुः अस्ति। अस्माभिः विचार्यते अध्यात्म मार्गे यदा अहं भवामि तदानीं तु मयि अभिमानः न भवति, अहंकारः न भवति, किन्तु शास्त्रेषु उक्तं वर्तते अभिमानं न करोमि, अहंकारं न करोमि, अयमपि एकः अहंकारः वर्तते। अथवा मयि अहंकारः नास्ति, मयि अभिमानः नास्ति, एतादृशः विचारः अपि अभिमानः एव, अहंकारः एव। तर्हि भगवत्पादैः बहु सरलतया अत्र प्रोक्तं यत् अभिमानं त्यज। तर्हि अत्र प्रश्नः भवति कस्य कस्य अभिमानः भवति, अहंकारः कस्य कस्य भवति। वस्तुतः शास्त्रेषु उक्तं वर्तते अष्टौ स्थानानि सन्ति येषाम् अभिमानः भवति। तत्र प्रमुखस्थानानि अत्र दर्शितानि सन्ति। भगवत्पादाः कथयन्ति अत्र तु पञ्चस्थानानि दर्शितानि सन्ति यद् एतेषाम् अभिमानः भवति। तर्हि कस्य कस्य अभिमानः भवति, कुत्र कुत्र अभिमानत्यागः अस्माभिः कर्तव्यः वर्तते। भगवत्पादाः लोटी कथयन्ति, अर्थात लोट लकारे कथयन्ति त्यज। तर्हि सद्गुरूणाम् आज्ञा वेदाज्ञा भवति। भगवत्पादाः
जगद्गुरवः आदिशंकराचार्याः यत् कथयन्ति यदादिशन्ति सा वेदाज्ञा भवति। कारणं वेदानां स्वभावः आज्ञाप्रदानं। पुराणानां स्वभावः अस्ति मित्रवद् निवेदनम्, अर्थात् विधिलिङ्गलकारः। वेदः कथयति चेत् लोट् लकारः, पुराणानि कथयन्ति चेत् विधिलिङ्गलकारः। एवञ्च साहित्यशास्त्रमप्यस्ति कान्तासंहिततयोपदेशयुजे। तर्हि तदपि एकं निवेदनमस्ति, तेन प्रकारेणापि कर्तव्यं वर्तते। कदाचित् पुराणानि आशीर्लिङ्गलकारे कथयन्ति, एवञ्च कान्तासंहिततयोपदेशयुजे इत्यत्र विधिलिङ्गलकारः वर्तते। वेदेषु लोट्लकारः नाम तत्र आदेशः एव भवति, तत्र निवेदनं न भवति। वेदः कथयति सत्यं वद, धर्मं चर, स्वाध्यायान् मा प्रमदः। एतेषु सर्वेषु स्थानेषु आज्ञा वर्तते, सत्यं वद। तर्हि अत्र वद धातु लोटि मध्यम पुरुष एकवचनम् आदेशः, धर्मं चर आदेशः, मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव, अतिथिदेवो भव, सर्वत्र लोट् लकारः। कारणं वेदवचनानि, कारणम् आज्ञापूर्णानि, कारणं तत्र आज्ञायाः अधिकारः, वेदः आदिशति। किन्तु यदा पुराणानि किमपि प्रेरयन्ति, पुराणानि किमपि कथयन्ति चेत् तत्र सत्यं ब्रूयात्, प्रियं ब्रूयात्, न ब्रूयात् सत्यमप्रियं, प्रियं च नानृतं ब्रूयात्, एषः धर्मः सनातनः। एवं प्रकारेण पुराणानि कथयन्ति। एवञ्च साहित्यशास्त्रे तु तथा प्रोक्तं वर्तते यत् कान्तासंहिततयोपदेशयुजे इति। काव्यं यशसेऽर्थकृते व्यवहारविदे शिवेतरक्षतये सद्यः परनिर्वृतये कान्तासंहिततयोपदेशयुजे। तर्हि अत्रापि अभिमानं त्यज इति भगवत्पादानाम् आज्ञा अस्ति। कारणं गुरुः आदिशति, राजा आदिशति, राजाज्ञा, गुरुवाज्ञा, वेदाज्ञा। एवं प्रकारेण केषाञ्चित् जनानाम् अबाधितः अधिकारः वर्तते, ते सदा सर्वदा आज्ञामेव कुर्वन्ति। भवतु वर्तमानकाले प्रायः सर्वेपि गुरवः न आदिशन्ति, निवेदयन्ति, किन्तु तेषाम् अधिकारः। तद्वत् एका राजाज्ञा अस्ति, राजा आदिशति चेद् वेदाज्ञा एव अस्ति इति स्वीकर्तव्यं, गुरुः आदिशति चेद् वेदाज्ञा एव अस्ति इति स्वीकर्तव्यं। कदाचित् गुरुः विधिलिङ्गे वा आशीर्लिङ्गे वदति चेदपि लोट्लकारे एव कथयति, एतदेव स्वीकर्तव्यं भवति। लोट्लकारे वा न कथयन्ति किन्तु विधिलिङ्ग वा आशीर्लिङ्गलकारे कथयन्ति इति तेषां सौजन्यमस्ति। पुराकाले तादृशी स्थितिः आसीत् यत् गुरवः लोट्लकारस्यैव प्रयोगम् अकुर्वन्, वर्तमाने न कुर्वन्ति। किमर्थम्? आदेशस्य स्थानं तु भवितव्यं, तादृशं स्थानं नास्ति चेत् कुत्र आदेशः? तर्हि तिस्रः आज्ञाः महत्वपूर्णाः सन्ति। प्रथमा आज्ञा अस्ति वेदाज्ञा, द्वितीया आज्ञा अस्ति गुरुवाज्ञा, तृतीया आज्ञा अस्ति राजाज्ञा। त्रयाणाम् आज्ञा भवति। अत्र भगवत्पादानां वचनम् इति कृत्वा अस्माभिस्तु वेदाज्ञा एव वर्तते इति स्वीकर्तव्यं। कारणं भगवत्पादाः कथयन्ति त्यजाभिमानम्, अभिमानं त्यज, अनेन अभिमानेन तव न लाभः केवलं हानिः एव वर्तते इति धिया भगवत्पादाः अत्र कथयन्ति अभिमानं त्यज। तर्हि स्वाभाविकः प्रश्नः भवति, यद् अभिमानः भवति किन्तु कस्मिन् विषये भवति, कस्य अभिमानः भवति? तर्हि अत्र सर्वप्रथम उक्तं कुलम्। एकः अभिमानः वा प्रथमं
यदस्ति तदस्ति कुलम। यस्मिन् कुले त्वमुत्पन्नः गजस्तत्र न हन्यते। यदि सिंहस्य कुले जन्म भवति चेत् तस्यापि एकः अभिमानः भवति, अहङ्कारः भवति। किन्तु अत्र उत्तमकुले उत्तमे स्थाने यदि अस्माकं जन्म जातं वर्तते चेत् तस्य कुलस्य अपि एकः अभिमानः भवति। अतः अत्र सर्वप्रथम उक्तं कुलं। वस्तुतः कस्मिन् कुले जन्मग्रहणं कर्तव्यमस्ति इति अस्माकं हस्ते नास्ति, किन्तु भगवत्कृपया देवकृपा प्रसादेन वा दैवेन अस्माभिः यत्र जन्म प्राप्तं तस्य कुलस्य एकः अभिमानः भवति। भगवत्पादाः कथयन्ति तं त्यज, तम अभिमानं त्यज। अर्थात् कुलस्य अभिमानः न कर्तव्यः। त्वया कुलं प्राप्तं नास्ति, परमात्मना प्रापितमस्ति। परमात्मना तत् कुलं प्रदत्तं वर्तते। किमर्थं तस्मिन् कुले त्वया अभिमानः कर्तव्यः? न कर्तव्यः। वा त्वया किमर्थं तत्र अहङ्कारः कर्तव्यः? न कर्तव्यः। अहङ्कारः न करणीयः। सर्वेपि जानन्ति अहङ्कारः न करणीयः। अतिदानात् बलिर्बद्धः अतिदर्पात् सुयोधनः विनष्टो रावणो लोल्यात् अति सर्वत्र वर्जयेत् इति प्रसिद्धम्। अभिमानस्तु लङ्कानरेशस्य रावणस्यापि न चिरं स्थितं वा अहङ्कारः अधिकः न स्थितः तर्हि अस्माकं तु का कथा इति सर्वेपि जानन्ति, किन्तु तथापि कुर्वन्ति। कदाचित् कदाचित् न कुर्वन्ति, अपि तु भवन्ति। तर्हि अभिमानः दूषणः, दोषः, बाधकः अध्यात्ममार्गे। अतः अत्र उक्तं त्यजाभिमानं। कुल प्रथमः शब्दः अस्ति। अत्र समस्तपदं वर्तते। कुलं च, गोत्रं च, नाम च, रूपं च, आश्रमश्च इति एतेषां सर्वेषां वा एतेषु सर्वेषु कुलगोत्रनाम रूपाश्रमेषु एवं प्रकारेण अस्ति इति कृत्वा अस्माभिः पदच्छेदपूर्वकम् एकैकस्य अभिमानस्य अत्र उल्लेखः करणीयः भवति। भगवत्पादैः स्थानानि दर्शितानि सन्ति। यदि एतस्य अभिमानं कर्तुं शक्यते वा मनुष्यः करोति तर्हि प्रथमः अभिमानः अस्ति कुलस्य। अभिमानशब्दः पुल्लिङ्गे अस्ति, अहङ्कारशब्दः पुल्लिङ्गे अस्ति। रामवद् रूपाणि भवन्ति, किन्तु रामे अभिमानः नासीत्। रूपाणि रामवद् भवन्ति। तर्हि कुलं पवित्रं जननी कृतार्था वसुन्धरा पुण्यवती च येन अपार संवित् सुखसागरेऽस्मिन् लीनं परं ब्रह्मणि यस्य चेतः। तद्वदत्र कुलं पवित्रं। कदाचित् पवित्रं कुलं प्राप्तम्, उत्तमकुले जन्म जातं चेत् कुलस्यापि अभिमानः भवति। शूरोऽसि, कृतविद्योऽसि, दर्शनीयोऽसि, पुत्रक यस्मिन् कुले त्वमुत्पन्नः गजस्तत्र न हन्यते। प्रसिद्धा कथा वर्तते। सिंहैः सह यदि अजापुत्रः बाल्यावस्थया एव निवसति, एवं च स एव अजापुत्रः अग्रे गत्वा सिंहैः सह वनविहारं कृत्वा यदि सन्मुखे गजः आगच्छति चेत् गजैः सह युद्धं कर्तुं प्रवृत्तः भवति अजापुत्रः। अन्ये सिंहसावकाः, सिंहबालकाः गजैः सह युद्धं कर्तुं प्रभवन्ति। अयम् अजापुत्रः अपि विचारयति, यदि एते सर्वेपि युद्धं कुर्वन्ति एवं च गजं मारयन्ति चेत् अहमपि कर्तुं शक्नोमि, अहमपि करिष्यामि। किन्तु तस्मिन् समये यः ज्येष्ठः सिंहः भवति सः सिंहः अजापुत्रं दृष्ट्वा कथयति, बाल्यावस्थायामेव तव माता मृता, वने अनाश्रितभावेन त्वं नवजातशिशुरूपेण वने त्वम् आसीः। तस्मिन् समये अस्माभिः विचारितं यदहम् एतस्य वनस्य नृपः अस्मि, वनराजः अस्मि इति कृत्वा मया सह अहं स्थापितवान्। एवं च मम बालकैः सह
तव पोषणमपि जातम्, अतः दर्शनेन दृष्ट्वा तथा वक्तुं शक्यते यदयम् अजापुत्रः बहु शोभते, बहु राजते। अतः तदर्थं, किन्तु यस्मिन् कुले तव जन्म जातमस्ति तस्मात् कुलात् गजेन सह युद्धं कर्तुं न शक्यते। मम पुत्रैः सह त्वं तिष्ठसि इति कृत्वा कदाचित् शूरः असि, मम पुत्रैः सह तव निवासः आसीत् इति कृत्वा कृतविद्यः असि, विद्याग्रहणमपि जातं। मम पुत्रैः सह तव निवासः आसीत् इति कृत्वा कदाचित् दर्शनीयः असि। पुत्रक इति बहु भावपूर्वकं तत्र स्वार्थे कन् प्रत्ययपूर्वकं पुत्रक इति सिंहेन अजापुत्राय उक्तम्। किन्तु यस्मिन् कुले त्वमुत्पन्नः गजस्तत्र न हन्यते। तव जन्म यस्मिन् कुले जातमस्ति तस्मिन् कुले गजस्तत्र न हन्यते, तत्र गजस्य वधं कर्तुं सामर्थ्यं नास्ति इति कृत्वा हे वत्स एतद् युद्धं मास्तु। मम पुत्राः करिष्यन्ति, कारणं तेषां जन्म तादृशे कुले सञ्जातः वर्तते इति धिया अत्र एकः सिंहः एवं प्रकारेण कथयति। कुलस्य अभिमानः भवति। भगवत्पादाः कथयन्ति कुलाभिमानं त्यज। कारणम् अस्माभिः चयनं न कृतमस्ति, एवं च अस्माभिः न प्राप्तं वर्तते कुलं। परमात्मना कदाचित् कर्मानुसारं तत् कुलं प्रदत्तं वर्तते। वर्तमानकाले तु एकमपि कुलं तादृशं नास्ति यत् कुलम् अभिमानं न करोति। सर्वेपि कुलानि अभिमानं कुर्वन्ति। वस्तुतः सर्वेपि कुलानि कदाचित् उत्तमानि स्युः, किन्तु पुराकाले तु यत् कुलम् उत्तमम् आसीत् तस्मिन् कुले ये समुत्पन्नाः आसन् तेषु अभिमानः आसीत्। भगवत्पादाः कथयन्ति कुलाभिमानं न कर्तव्यम्। द्वितीयः अभिमानस्य विषयः अस्ति गोत्रम्। कारणम् इदं सर्वं गात्रेण सह युक्तं वर्तते। गोत्रमपि यावत् कालपर्यन्तं गात्रम् अस्ति। मनुष्यं विहाय अन्ये ये जीवाः सन्ति तेषां सर्वेषामपि जीवानां गात्रमस्ति, गोत्रं नास्ति। तथापि ते जीवन्ति, व्यवहरन्ति, तेषां जीवनं चलति। अस्माभिः विचार्यते किमर्थं तेषां गोत्रं नास्ति। गात्रम् अर्थात् शरीरम्। पुराकाले अस्माभिः शरीराय अन्ये के शब्दाः सन्ति तस्मिन् विषये विचारः कृतः आसीत्। कलेवरं, गात्रं, शरीरं, वपुः। तर्हि एतस्मिन् विषये भगवद्गीतायामपि एकं नाम प्रदत्तं वर्तते, इन्द्रियग्रामः। भगवता श्रीकृष्णेन अयम् एकः शब्दः प्रयुक्तः वर्तते। भगवद्गीतायां 6 अध्याये इन्द्रियग्राम शब्दः अस्ति। इन्द्रियग्रामः अर्थात् इन्द्रियाणां ग्रामः इति इन्द्रियग्रामः अर्थात् शरीरम्। तर्हि अत्र पुनः उक्तं गोत्रम्। यस्य गात्रं तस्य गोत्रम्। किन्तु मनुष्यं विहाय अन्यत्र इयं व्यवस्था नास्ति। यत्र अस्माकं स्थितिः तत्र गोत्रव्यवस्था वर्तते। भगवत्पादानाम् इदं वचनमस्ति, अध्यात्ममार्गे न कुलं भवति, न गोत्रं भवति, न नाम भवति, न रूपं भवति, न आश्रमः भवति। वस्तुतः एतेषां सर्वेषामपि भगवत्पादैः व्यतिरेकः कृतः अस्ति, अन्वयः कृतः नास्ति। अध्यात्ममार्गे बाधकतत्त्वानि इमानि सन्ति। यदा मनुष्यः साधनायाम् उपविशति तदा तेन स्वकुलस्य विचारः न कर्तव्यः, स्वगोत्रस्य विचारः न कर्तव्यः, स्वनाम्नः विचारः न कर्तव्यः, स्वस्य रूपं कीदृशं तस्य विचारः न कर्तव्यः, सः कस्मिन् आश्रमे तिष्ठति तस्य विचारः न कर्तव्यः। बाधकतत्त्वानि इमानि सन्ति। सद्गुरुः एव कथयति, कारणं सद्गुरुः एतेभ्यः सर्वेभ्यः
मुक्तः अस्ति। एतानि दूषणानि सद्गुरौ न भवन्ति इति कृत्वा उक्तं वर्तते। यस्यान्तं नास्ति मध्यं न हि करचरणं नाम गोत्रं न सूत्रं नो जातिर्नैव वर्णो न भवति पुरुषो नो नपुंसं न च स्त्री नाकारं नो विकारं नहि जनि मरणं नास्ति पुण्यं न पापं तत् एतेषु सर्वेषु अपि कुत्रचित् एकस्मिन्नपि विषये तस्य प्रवृत्तिः गतिः नास्ति। नाकारं नो विकारं नहि जनि मरणं नास्ति पुण्यं न पापं नो तत्त्वं तत्त्वमेकं सहज समरसं सद्गुरुं तं नमामि। एवं प्रकारेण यः सद्गुरुः अस्ति तेषु वा तस्मिन् सद्गुरौ वा तेषु सद्गुरुषु एतानि दूषणानि न भवन्ति। न पुरुषः न स्त्री न नपुंसं न गोत्रं न गात्रं न नाम न रूपं न स्थानं न आश्रमः। एतत्तु एकं तत्त्वम् अस्ति। तस्य आदिः न भवति, मध्यभागः न भवति, अन्तभागः न भवति। कीदृशम् अनादिकालादिदं तत्त्वं चलति तस्य सम्यक् प्रकारेण अत्र निरूपणं कृतमस्ति। एतद् यदि पूर्णं पद्यं सम्यक् प्रकारेण अवगन्तव्यमस्ति चेत् अयं श्लोकः अस्माभिः स्मर्तव्यः भवति। यस्यान्तं नास्ति मध्यं न हि करचरणं नाम गोत्रं न सूत्रम्। अर्थात् शारीरिकदृष्ट्या गुरुः नास्ति। तत्तु एकं तत्त्वमस्ति। नो तत्त्वं तत्त्वमेकम्। अर्थात् अन्यैः तत्त्वैः वा अन्येभ्यः तत्त्वेभ्यः इदं तत्त्वं भिन्नं वर्तते। तादृशम् एकं गुरुतत्त्वं वर्तते, तदत्र प्रोक्तमस्ति। अत्रापि भगवत्पादाः कथयन्ति यत् कुलाभिमानं त्यज, तदनन्तरमुक्तं गोत्राभिमानं त्यज। गुरोः किमपि गोत्रमपि न भवति। संस्कृतभाषायां तथा प्रोक्तं वर्तते यत् त्रान्तशब्दाः क्लिबन्ते। यस्य यस्य शब्दस्य पृष्ठे त्र आगच्छति, त्रकारः, यथा गोत्रं गात्रं पत्रं नेत्रं चित्रं चरित्रं, यत्र यत्र त्र अस्ति, पात्रं गात्रं, ते सर्वेपि शब्दाः नपुंसकलिङ्गे भवन्ति। कलत्रं, किन्तु तत्र केचन अपवादाः सन्ति। तत्र एकः अस्ति पुत्रः, द्वितीयः अस्ति छात्रः, तत्र त्रकारः वर्तते पृष्ठे, किन्तु नपुंसकलिङ्गे सः शब्दः न भवति। यथा पुत्रः पुत्रौ पुत्राः, छात्रः छात्रौ छात्राः वा छात्रा छात्रे छात्राः। किन्तु प्रायः सर्वेपि शब्दाः नपुंसकलिङ्गे भवन्ति। के शब्दाः? यस्य शब्दस्य पृष्ठे त्रकारः आगच्छति। तर्हि अत्र अस्ति गोत्रं गात्रं पात्रं पत्रं चित्रं चरित्रं कलत्रं, सर्वेपि शब्दाः। भवन्तः यदि विचारपूर्वकम् अत्र किमपि चिन्तनं विधास्यन्ति चेत् तेषां शब्दानां काचित् एका आवली प्रदत्ता वर्तते वा सन्ति नामानि, शब्दाः सन्ति तादृशाः। तर्हि गोत्रं, तदनन्तरम् उक्तं नाम। भवतु आङ्ग्लभाषायां तु तथा उच्यते यत् नाम एव नाम्नि किं स्थापितं वर्तते, वाट् इस् देयर् इन् द नेम्। तादृशं कदाचित् एकं वाक्यम् अस्माभिः पूर्वं कुत्रचित् श्रुतं वर्तते। नाम्नि किम् अस्ति? तथा नास्ति। नाम्नि अस्ति, किन्तु नाम सर्वस्वं नास्ति। नाम्नः महत्त्वम् अस्ति इति कृत्वा अस्माकं भारतीयपरम्परायां नामकरणसंस्कारः वर्तते। नाम्नः महत्त्वमस्ति, किन्तु यथा यथा अध्यात्ममार्गे अस्माकं प्रवृत्तिः भवति तथा तथा नाम्नः अपि मोहः त्याज्यः। किं नाम धेयम् इति अस्माभिः कदाचित् पृच्छा क्रियते। भवतः नाम किं, भवत्याः नाम किम्? एतत् सर्वम् अनेन प्रारम्भः भवति, किन्तु प्रारम्भदशायां योग्यम्। अन्तिमदशायां नाम्नः महिमा नास्ति, तद् विस्मर्तव्यं। मम नाम किम् अस्ति, अहं विस्मृतवान्। तादृशी अवस्था आगच्छति चेत् उत्तमम् इति उक्तम्। अतः नाम्नः अपि कदाचित् अभिमानः भवति। अतः तदपि त्यज। भगवत्पादैः उक्तं नामाभिमानं त्यज।
अत्र एकस्य एकस्य पृष्ठे अभिमानशब्दः योजनीयः भवति। यथा कुलाभिमानं त्यज, गोत्राभिमानं त्यज, नामाभिमानं त्यज। तदनन्तरं पुनः उक्तं रूपं। रूपं रूपस्यापि अभिमानः भवति। सौन्दर्यं कदाचित् परमात्मना प्रदत्तमस्ति चेत् दर्पणे दृष्ट्वा सः विचारयति, ओ मादृशः अन्यः पृथिव्यां न राजते, अहं तु त्रिभुवनसुन्दरः अस्मि। दर्पणे दृष्ट्वा सर्वैः तादृशः विचारः क्रियते। अस्माभिस्तु परम्परया श्रुतं वर्तते, गुरोः मुखात् श्रुतमस्ति यद् यदा यदा कश्चित् जीवः मनुष्यशरीरं धृत्वा भूतलं प्रविशति, भूमौ आगच्छति, पृथिव्याम् अवतरति, तस्मिन् तस्मिन् समये ब्रह्मा तस्य जीवस्य कर्णे एकं वाक्यं कथयति, त्वादृशः अन्यः मया न निर्मितः, त्वादृशः अन्यः भूतले नास्ति, त्वं सर्वाङ्गसुन्दरः असि इति कर्णे कथयित्वा ब्रह्मा प्रेषयति। अत्र आगत्य अस्माभिः सर्वैः तथा विचार्यते। दर्पणं विलोक्य वयं सर्वेपि तथा विचारयामः यद् मादृशः अन्यः कोऽपि नास्ति। कीदृशं सौन्दर्यमस्ति, ओह अद्भुतं सौन्दर्यमस्ति। तर्हि निजरूपं दृष्ट्वा अस्माकम् अध्यात्ममार्गे तथा प्रोक्तमस्ति यत् त्वया रूपं न द्रष्टव्यमस्ति, स्वरूपं द्रष्टव्यमस्ति। यदि द्रष्टव्यमेव अस्ति चेत् स्वरूपं पश्य, रूपं मा पश्य। रूपे जराया भयम्। वैराग्यशतके उक्तं वर्तते राजर्षि भर्तृहरिणा, यदि रूपमस्ति चेत् रूपमपि जरायाः बिभेति, अर्थात वृद्धावस्थायाः बिभेति। अत्र वृद्धावस्थायाः जरायाः इति पंचमी भयेन, पंचमी विभक्ति अस्ति। यादृशं तादृशं रूपं भवतु, किन्तु वृद्धावस्थायाः ग्रहणं तु आगमिष्यत्येव, यथा सूर्यग्रहणं चन्द्रग्रहणं भवति इति। भवतु कदाचित् वर्तमानकाले बाल्यावस्थायां यादृशम् अस्माकं सौन्दर्यमासीत् तादृशं सौन्दर्यम् इदानीं नास्ति। इदानीं कदाचित् यादृशं सौन्दर्यमस्ति, रूपमस्ति, तादृशं रूपं सौन्दर्यं वृद्धावस्थायां पुनः न भविष्यति। तर्हि किमर्थम् अभिमानः? अतः भगवत्पादैः उक्तं यत् रूपाभिमानं त्यज। तदनन्तरम् अग्रे उक्तम् आश्रमेषु, अर्थात् आश्रमस्यापि एकः अभिमानः भवति। यदहं ब्रह्मचर्याश्रमे अस्मि, मम विद्याकालः चलति, अहं गृहस्थाश्रमे अस्मि, मम गार्हस्थ्य जीवनं बहु सम्यक् प्रकारेण चलति, अहं वानप्रस्थाश्रमे अस्ति, मया संसारः त्यक्तः, अहं सन्न्यस्त आश्रमे अस्मि, यद् मया इदानीं वानप्रस्थाश्रमः अपि अतीतः, यापितः, पूर्णः जातः सः कालः, इदानीम् अहं सन्न्यासी अस्मि, अहं ब्रह्मचारी अस्मि। तर्हि स्वाभिमानम् एवं च अभिमानः एतद्वयमपि भिन्नमस्ति, किन्तु एकस्यापि अत्र आवश्यकता नास्ति। स्वाभिमानविषयेपि आवश्यकता नास्ति, अभिमानस्तु त्याज्यः एव इति भगवत्पादानाम् आदेशः वर्तते। अतः उक्तम् आश्रमाभिमानं त्यज। आश्रमस्यापि अभिमानः न कर्तव्यः, एतदुक्तम्। तत्र पंचदशी इत्याख्यः एकः ग्रन्थः अस्ति वेदान्तशास्त्रस्य। तत्र प्रोक्तं वर्तते अस्ति भाति प्रियं रूपं नाम चेत्यांश पंचकम् आद्यत्रयं ब्रह्मरूपं मायारूपं ततोद्वयम्, तादृशं प्रोक्तं वर्तते। किं तात्पर्यम् एतस्य? तर्हि अस्ति भाति प्रियम्, एते त्रयः शब्दाः। येषां त्रयाणां शब्दानाम् अर्थः भवति सच्चिदानन्दरूप, एतादृशः अर्थः भवति। अस्ति अस्तित्वं, सत्ता, भाति सौन्दर्यं, प्रियम्, अस्ति भाति प्रियं रूपं नाम चेत्यांश पंचकम्, एतत् पंचकं वर्तते। अस्ति भाति प्रियं रूपं नाम इति पंचकं वर्तते। तर्हि एतस्मिन् पंचके आद्यत्रयं, प्रारम्भे यत्त्रयम् अस्ति तद् ब्रह्मरूपं। ब्रह्म अर्थात ईश्वर तत्वं वक्तुं शक्नोति। यदि विभुः कथयति मम सदा सर्वदा सत्ता अस्ति, सदा सर्वदा मयि ज्ञानमस्ति, सदा सर्वदा मम सौन्दर्यमस्ति चेत् तत् शक्यमस्ति, सः वक्तुं शक्नुयात्, कारणं सच्चिदानन्दरूपाय। किन्तु
आद्यत्रयं ब्रह्मरूपं मायारूपं ततोद्वयम् अन्यद् यद्वयमस्ति। माया शब्दविषये यदि कश्चित् पृच्छति का माया, किं नाम माया, तर्हि तत्र बहु सरलाभ्यां शब्दाभ्यां कथितं नाम एवं रूपम्। एतयोः द्वयोः मोहः अस्ति, सा एव माया अस्ति। यः मनुष्यः नाम्नः अधिकं विचारं करोति, अधिकं विचारयति, एवं च रूपविषये अधिकं विचारयति चेत् सा माया अस्ति। मनुष्यः तथा विचारयति, नाम्नः विचारं करोति, मम नाम्ना अस्ति, मम यशः अस्ति, मम कीर्तिः अस्ति, मम नाम्नः प्रभावः अस्ति। यः कोऽपि जनः यत्र कुत्रापि गत्वा मम नामोच्चारणं करोति चेत् कार्यं झटिति भवति, इयं माया वर्तते। एवं च रूपम्, एतदपि इदमपि मायातत्त्वं मायारूपं वर्तते। तर्हि अस्ति भाति प्रियं रूपं नाम चेत्यंश पंचकम् आद्यत्रयं ब्रह्मरूपं मायारूपं ततोद्वयम्। तर्हि पंचकेषु आद्यत्रयमस्ति, तद् ब्रह्मरूपम् अर्थात् ब्रह्मतत्त्वं वक्तुं शक्नोति। एवं च अन्यद् यद् अवशिष्टद्वयमस्ति तद् मायारूपं वर्तते। अत्रापि भगवत्पादैः प्रोक्तं यत् शवाश्रितेषु अर्थात यस्मिन् शरीरे इदानीं प्राणाः सन्ति, किन्तु यदा प्राणाः निर्गमिष्यन्ति तदानीं एतस्य शरीरस्य संज्ञा भविष्यति शवरूपेण। यदिदानीं शवः, तर्हि एतस्य यस्य शरीरस्य मरणं निश्चितमस्ति, मरणधर्मः येन शरीरेण संलग्नः अस्ति, तस्य शरीरस्य किमर्थम् एतावती माया, सा त्याज्या, तद् अभिमानं त्यज इति उक्तम्। अत्र स्थूल शरीरस्य काचित् चर्चा पूर्वपदे वर्तते, उत्तरपदे काचित् भिन्ना चर्चा वर्तते। तां चर्चां वयम् अग्रे द्रक्ष्यामः। कालः सञ्जातः इति कृत्वा अयं जनः अत्रैव विरमति। धर्मस्य विजयो भूयाद् अधर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम आनन्दः आनन्दः आनन्दः। ओम।